श्रीमान् वेङ्कटनाथार्य कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा कृति. श्लोकं 481. रत्नसामान्यपद्धति. उदर्चिषस्ते रङ्गेन्द्रपादावनि बहिर्मणिन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन्. उदर्चिषस्ते रङ्गेन्द्रपादावनि बहिर्मणिन् अन्तर्मणिरवं श्रुत्वा मन्ये रोमाञ्चिताकृतीन्. विदेहि शौरेर्मणिपादुके त्वं विपद्यमाने मयिरश्मिजालैः आसीतताम् अन्तककिङ्कराणां वित्रासनान् वेत्रलता विशेषान् मुकुन्दपादावनि मध्यनाट्या मूर्धन्यया निष्पततो मुमुक्षोः आब्रह्मलोकात् अवलम्बनार्थं रत्नानि ते रश्मिगणं सृजन्ति असूर्यभेद्यां रजनीं प्रजानाम् आलोकमात्रेण निवारयन्ति अमोघवृत्तिर्मणिपादरक्षे मुरद्विषो मूर्तिमती दयात्वं रङ्गेशपादावनितावकानां रत्नोपलानां द्युतया स्फुरन्ति श्रेयःफलानां श्रुतिवल्लरीणाम् उपक्नशाखा इव निर्व्यपायाः कस्यापि पुंसः कनकापगायाः पुण्ये सलिलं पुलिने शयालोः समीपवृत्तिर्मणिपादुके त्वं संवाहयन्तीव पदं करैस्वैः दिदृक्षमानस्य परं निदानं स्नेहान्विते योगदशाविशेषे संवित्प्रदीपं मणिपादरक्षे सन्तुक्षयन्तीव मरीचयस्ते समाधिभाजां तनुते त्वदीया रङ्गेशपादावनिरत्नपङ्क्तिः स्थानं प्रयातुं तमसः परं तत् प्रदीपकृत्यं प्रभया महत्या बध्नासि रङ्गेश्वरपादरक्षे मन्ये यदार्हं मणिरश्मिजालैः सेवानतानां त्रिदशेश्वराणां शेषापढीं शेखरसन्निकृष्टां भजन्ति रङ्गेश्वरपादरक्षे प्रकल्पयन्तो विविधान् पुमर्तान् उदर्चिषः चिन्तयतां जनानां चिन्तामणित्वं मनयस्त्वदीयाः नादस्य दत्ते नदराजकन्या पादुं शुभान् पादनकेन्दुरश्मीन् मणिप्रभाभिः प्रतिपन्नपक्षां लीलाचकोरीमिव पादुके त्वां जनस्य रङ्गेश्वरपादुके त्वं जातानुकम्पा जनयस्य यत्नात् आकृष्य दूरान् मणिरश्मिजालैः अनन्यलक्ष्यानि विलोचनानि रङ्गेशपादावनितावकीनैः स्पृष्टा कदाचित् मणिरश्मिपाशैः कालस्य घोरं न भजन्ति भूयः कारागृहान्तेषु कशाभिघातं रत्नानि रङ्गेश्वरपादरक्षे त्वदाश्रितानि अप्रदिकैर्मयूकैः आसेदुषीणां श्रुतिसुन्दरीणां वितन्वते वर्णनिचोललक्ष्मीं निद्रारसप्रणयिनो मणिपादरक्षे रङ्गेश्वरस्य सविधं प्रतिबध्यमाना शय्या फणीन्द्रमभितो भवती विदत्ते रत्नांशुभिर्यवनिकामिव दर्शनीयां सद्यस्त्वदुद्ग्रहदशा नमिताकृतीनां श्रस्तां शुकं निजरुचा मणिपादुके त्वं पद्मासहायपरिवारविलासिनीनां पट्टां शुकैरिव पयोदरमावृणोषि देवस्य रङ्गवसतेः पुरतः प्रवृत्तैः उद्धूतविश्वतिमिरां मणिरश्मिजालैः मन्ये मदीयहृदया यदनप्रवेश माङ्गल्यदीपकणिकां मणिपादुके त्वाम् आकीर्णरत्ननिकरां मणिपादुके त्वां रङ्गेश्वरस्य ललितां विपणीं प्रतिमः यत्संश्रयेण भवति स्थिरभक्तिमूल्यं कैवल्यमत्र जगतां क्रयविक्रयार्हं व्यङ्क्तुं क्षमं भगवतो जगदीश्वरत्वं वज्राङ्कुशध्वजसरोरुहचक्रचिह्नम् आश्लिष्य निर्भररुचिं मणिपादुके त्वाम् आसीत् अनाभरणसुन्दरमङ्घ्रिपद्मं रत्नाप्रभापटलचक्रमनोहरात्वं पद्मारुणं पदमिदं त्वयि रङ्गभर्तुः मन्ये तदेतदुभयं मणिपादरक्षे
चक्राब्जमण्डलमकिञ्चन रक्षणार्हं त्रासात् स्वयं प्रणमतां तनुजेश्वराणां सङ्गे वलूनशिरसाम् अपि मौलिरत्नैः आयोजयति अनुकलं मणिपादुके त्वां शैरन्द्रिकेव मुरवैरिकृपानदारा आस्कन्दनानि विबुधेन्द्रशिखामणीनां त्वामाश्रितानि असुरसूदनपादरक्षे रत्नानि ते स्तुतिसुवर्णपरीक्षणार्थे नूनं भजन्ति निकषोपलतां कवीनां पादावणि प्रणयिनां प्रतिपादितार्थां क्रीडासरोजमिव शौरिपदं वहन्तीं प्रत्युक्तरत्ननिकरप्रतिपन्नशोभां पश्यामि रोहणगिरेः अधिदेवतां त्वां यामेव रत्नकिरणैर्मणिपादरक्षे चूडापदे तनुभृतां भवती विदत्ते चक्रादिदैवतशिखामणिरज्यमानैः तामेव ते प्रकटयन्ति पदैरभिज्ञां रत्नाङ्कुरैः अविरला मणिपादरक्षे पाकोन्मुखैर्परिगता पुरुषार्थसस्यैः देवेन रङ्गपदिना जगदां विभूत्यै केदारिकेव कृपया परिकल्पिता त्वं निर्धूतमोहतिमिरास्तवरत्नदीपैः निर्विश्यमानविभवं नधराजपुत्र्या प्रत्यक्षयन्ति निगमान्तनिगूढमर्थं पादावणी त्वयि निवेशितभावबन्धाः रत्नोपलप्रकरसम्भव एष दूरात् रङ्गाधिराजचरणावणितावकीनः आर्द्रापराधपरिखिन्नधियां प्रजानाम् आश्वासनार्थैव भाति करप्रसारः व्यामुह्यतो विषयिबालमृगान्मदीयान् संसारघर्मजनितासु मरीचिकासु पादावणी प्रगुणरत्नमयूकजालैः आकृष्य विश्रमय केशवकान्तिसिन्धौ अन्तर्निधाय मुनिभिः परिरक्ष्यमानाम् आत्मीयरश्मिगुणितां मणिपादरक्षे रङ्गेशपादकमलप्रतिपन्नमुद्रां नीवीम् अवैमि भवतीं निगमान्तवाचां रामस्य रङ्गवसदेश्चरणानुषङ्गात् काष्ठां गतं भुवनपावनतां ददाना पादावणी प्रचुररत्नशिला निबद्धा संसारसन्तरणसेतुरसिप्रजानां दिविषन्मकुटेषु सञ्चरन्त्याः प्रचुरस्ते मणिपादुके प्रकाशः दिविरङ्गपदेर्महोत्सवार्थं वितता वन्दनमालिकेव भाति प्रभवन्ति दवीयसां स्वभावात् तव रत्नानि मुकुन्दपादरक्षे अयसामिव हन्त लोहकान्ताः कठिनानां मनसां विकर्षणाय परिपश्यति देवि रङ्गनादे रहसि त्वं सविदे निविश्य लक्ष्म्याः परिपुष्यसि रत्नधामभिः स्वैः अनुसूयेव मनोज्ञमङ्गरागं तव रत्नकरार्पितं नवीनं परिगृह्य स्थिरम् अंशुकं मनोज्ञं जरदं शुकवत् सुखेन देहं कृतिनः केशवपादुके त्यजन्ति अभितो मणिपादुके निबद्धैः कृतसंस्कारविशेषमात्मरत्नैः कुरुते भवती पदं मुरारेः कठिनेऽस्मिन् हृदि मे निवेशयोग्यं निजरत्नकराञ्चलैर्मदीयान् अपराधान् अवधूय दत्तसाम्या रमया सहितस्य रङ्गभर्तुः पदयोरर्पय पादुके स्वयं मां रश्मिजालपरिवेशबन्धुरा रङ्गभूमिपतिरत्नपादुके विश्वलोचनविहङ्गहारिणी वागुरेव वितता विराजसे मानसाम्बुजविकासहेतुभिः सेविता मणिगणैः प्रभाकरैः पादुके वहसि सद्भिराश्रितां देवि विष्णुपदसम्पदं नवाम् अधिशैतपणीश्वरस्य शौरेः
स्वयमधिरूढपदोपदानपार्श्वा मणिवलयजुषाकरेण मन्दं स्पृशसि पदावनिपादयोर्युगं तत् भवत्यन्ते त्वां प्रणदस्य जन्तोः तदोकोग्रज्वलनं तत्प्रकाशैः यथो नाढ्या मध्यमया विनिर्यन् गतिं विन्देत् केशवपादरक्षे अशिथिलपरिणद्धा रश्मिजालैर्मणीनां दुरितगमतमं नः पारमारोपयन्ति कमलनयनमाद्यं कर्णधारं ददाना भवसि भवपयोदेहे पादुके पोतपात्री मणिगणकिरणैस्ते कल्पिते गुल्मपेदे मृगयुरिव कुरङ्गीं त्वां पुरस्कृत्य भव्यां हरति चरणरक्षे भक्तिपाशावरुद्धं हृदयहरिणयूतं प्राणिनां रङ्गनाथः परिचितपदमूला पादुके रङ्गिणस्त्वं प्रभवति भुजमध्ये कौस्तुभोऽयं तदापि भवति स्पृशम् अधस्तात् तेजसा भव्यभूम्ना शलभितदुरितानां तावकानां मणीनां कल्पश्रेणी दिनपरिणदौ जन्तुजाले प्रसूप्ते विश्वव्याप्ते जगति तमसा पादुके तादृशेन स्त्यानालोकैस्तव मणिगणैः वासगेहप्रदीपाः सम्पद्यन्ते सहकमलया जागरूकस्य यूनः श्रीरङ्गेन्दोः चरणकमलद्वन्द्वसेवावलेपात् आरूढायां त्वयिमखभुजाम् आनतान् मौलिभागान् तेषां चूडामणिभिरनगैः तावकानां मणीनां केशाकेशी प्रभवति मितस्त्रासलेशोज्झितानां त्वद्रत्नोपलरश्मिपञ्जरतनुत्राणं स्थिरं बिभ्रतः माधर्माधवपादुके न तु पुनर्हस्तैः स्पृशन्त्याकुलैः दूरोत्सिक्तदुराट्य जिह्मगभिलद्वापालकोपानल ज्वालामित्रकठोरवेत्रलतिका दत्तार्थचन्द्रं वपुः संवर्तोदितसूर्यकोटिसदृशीं रङ्गेशपादावनि प्रस्तौषी प्रदियत्नरत्ननिकर ज्योतिश्छटाम् उद्भटां तन्मन्ये तदनन्यसूरिपरिषत् मध्ये निवेशायनः तादृक्वासरसेऽपि भेत्तुम् अचिरात् अस्माकम् अन्धं तमः सलिलं विन्यस्य त्वयि चरणरक्षे निजपदं यदृच्छा निष्क्रान्ते विहरति हरौ रङ्गरसिके दिशासौदान् अष्टौ जनयसि तदा निर्भरमिलन् मणिच्छाया माया गणकटितकेतुव्यतिकरान् महार्कैः आश्लिष्टा मणिभिः अवधूतद्युमनिभिः कथञ्चित् क्षेत्रज्ञैः अधिगतपदाम् अम्ब भवतीं मुकुन्देन त्रातुं पदकमलमूले विनिहितां निराबाधां मन्ये निधिमनकवाचां निरवधिं तापत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्गं तेजस्त्रिदयम् इदं ते शङ्गे रङ्गेन्द्रपादुके तेजः तापत्रयं निरुन्धे पचति कषायान् विशोषयति पङ्गं तेजस्त्रिदयम् इदं ते शङ्गे रङ्गेन्द्रपादुके तेजः। कवितार्घ्यसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यकृतिषु श्रीरङ्गनाथपादुका सहस्रे रत्नसामान्यपद्धति पञ्चदशी। मुखबाहुरुपादेभ्यो वर्णान् सृष्टवदप्रभोः प्रपद्ये पादुकां रत्नैः व्यक्तवर्णव्यवस्थितं मुखबाहुरुपादेभ्यो वर्णान् सृष्टवदप्रभोः प्रपद्ये पादुकां रत्नैः व्यक्तवर्णव्यवस्थितं मणिभिः सितरक्तपीतकृष्णैः भवती काञ्चन पादुके विचित्रा युगभेदविकल्पितं मुरारेः युगपत् दर्शयतीव वर्णभेदं नवरत्नविचित्रिता मुरारेः
पदयोस्त्वं मणिपादुके विभासि नवकण्डवती वसुन्धरेव प्रणयात् जन्मभुवं समाश्रयन्ति सहसा विनिवेद्य सापराधान् त्वदधीनस्वपते मुकुन्दपादे अर्णोपलशक्तमौक्तिकश्रीः स्मयमानेव विभासि पादुके त्वं बहुरत्नसमुद्भवं मयूकम् तव मन्ये मणिपादुके मुरारेः चरणोपगतं मयूरपिञ्चं मकुटारोहणसाहसं प्रमाष्टुं प्रभया हरिनीलमौक्तिकानां विकसन्त्यादिशसीव पादुके त्वं मधुभिच्चरणारविन्दलक्ष्म्याः सृजमिन्दीवरपुण्डरीकबद्धां तव माधव पादुके मणीनां प्रभया देवी सितासितारुणानां वहते गिरिशस्य मौलिगङ्गा कुमुदेन्दीवरपद्मकाननानि पृथग्विधानां द्युतिभिर्मणीनां त्वां पादुके लोहितशुक्लकृष्णां विहारहेतोर्हिहरङ्गभर्तुः पदानुशक्तां प्रकृतिं प्रतीमः तमालनीलद्युतिमिन्द्रनीलैः मुक्तानुविद्धां मणिपादुके त्वाम् अवैमिरङ्गेश्वरकान्तिसिन्धौ वेलाम् अविश्रान्तगतागतार्हम् अवैमिरङ्गेश्वरपादुकाभ्याम् अकालकाल्यं विभवं विधातुं वज्रेन्द्रनीलव्यपदेशदृश्यं बन्दीकृतं नूनम् अहस्त्रियामं पदस्य गोप्त्री भवती मुरारेः मणिस्पृशा मौक्तिकरत्नभासा अन्तर्दृशां साञ्जनया मुनीनाम् अनक्तिकर्पूरशलाकयेव मुक्ता मयूकप्रकरैः सुभद्रा कृष्णा महेन्द्रोपलरश्मिजालैः मान्या मुरारेर्मणिपादुके त्वं विहारयुक्ता विजयं वृणोषि विचित्रवर्णा मणिपादुके त्वां छन्दोमयीं सामनिबद्धगीतिं मुनीन्द्रजुष्टां द्विपदां मुरारेः प्रत्यायिकां काञ्चिदृशं प्रतीमः प्रसेदुषि गोत्रपिदप्रणामैः पुष्णासि रङ्गेश्वरपादुके त्वं मणिप्रभा संवलनाभदेशात् प्रायस्तदर्हानि शराशनानि शोणाश्मनां तव हरिन्मणिरश्मिभिन्नं बालातपं बलिविमर्दनपादरक्षे श्यामीकृतं शुकशकुन्दगणप्रवेशात् सङ्गे सतां किमपि शालिवनं विपक्वं सम्पिद्यमानमणिविद्रुममौक्तिकश्रीः सैरन्ध्रिकेव भवती मणिपादरक्षे प्रस्तौतिरङ्गनृपते चरणारविन्दे कस्तूरिकागुष्टृणचन्दनपङ्कचर्चाम् आतन्वतीम् असुरमर्दनपादरक्षे शुद्धान्तपक्ष्मलदृशां मदनेन्द्रजालं वैहारिकीं विविधरत्नमयूकलक्षात् मन्ये समुद्वहसि मोहनपिञ्चिकां त्वं रत्नैर्व्यवस्थितशितासितशोणवर्णैः आलोकवद्भिः अजहत् श्रुतिसन्निकर्षैः द्रष्टुं मुकुन्दचरणौ अनिमेषदृश्यौ सन्दृश्यसे जननि सम्प्रदनेत्रपङ्क्तिः गारुत्मदान्त्रितमौक्तिकपङ्क्तिलक्ष्यात् दूर्वा मधुकरचितं दुरितोपशान्त्यै मादस्वयं वहसि मुग्धधियां प्रजानां मङ्गल्यमाल्यमिव माधव पादुके त्वं रङ्गाधिराजपदरक्षिणि राजते ते वज्रोपसङ्घटितमौक्तिकविद्रुमश्रीः सक्ताशिरं मनसि संयमिनां निवासात् सूर्येन्दुवह्निमयमण्डलवासनेव आसक्तवासवशिला सकलास्त्वदीयाः पद्मासहायपदरक्षिणि पद्मरागाः प्रत्यक्षयन्ति कमपि भ्रमरापि लीनं पादारविन्दमकरन्दरसप्रवाहम् अन्तःपुराणि समयेषु अभिगन्तुमेका रङ्गेसितुः ज्ञपयसीव पदावनि त्वं मुक्तां शुजालमिलनात् रुचिरैप्रवाळैः बिम्बाधरं स्मितविशेषयुतं प्रियाणां रङ्गेश्वरस्य मृगयो चरणावशक्तं
रक्षकबीन्द्रमकुटेषु निवेशयोग्यां मन्ये पदावन्निबद्धविचित्ररत्नां मायामृगस्य रचितामिव चर्मणा त्वं बध्नासि रङ्गवदि विभ्रमपादुके त्वं मायाकिरातमुकुटे नवबर्हमालाम् आकृष्टवासवतनुश्चकलैर्मणीनाम् अन्योन्यसङ्घटितकर्पूरितैर्मयूकैः अन्योन्यबन्धुरहरिन् मणिपद्मरागा रङ्गेश्वरस्य चरणावनिराजसे त्वम् आत्मोपमानविभवात् चरितार्थयन्ती शैलात्मजा गिरिशयोरिव मूर्तिमेकां तापत्रयप्रशमनाय समाश्रितानां सन्तर्षितारुणसितासितरत्नपङ्क्तिः पुष्णासि रङ्गनृपतेर्मणिपादुके त्वं प्रायः सरोजकुमुदोत्पलकाननानि देहद्युतिं प्रकटयन्ति महेन्द्रनीलाः शौरेः पदाम्बुजरुचिं तव पद्मरागाः अन्योन्यलब्धप्रभाकतया त्वमीशाम् आबाधिकान्तिरपरा मणिपादरक्षे आकीर्णमौक्तिकहरिन् मणिपद्मरागाम् अम्बोजलोचनपदावनि भावये त्वां तत्पादविश्रमजुषां श्रुतिसुन्दरीनां वर्णोपधानमिव मौलिनिवेशयोग्याम् आसन्नवासवशिलासकलास्त्वदीयाः पद्मे क्षणस्य पदरक्षिणि पद्मरागाः सम्भावयन्ति समये क्वचिदुष्णभानोः सद्यप्रसूदयमुना सुभगाम् अवस्थां मुग्धेन्द्रनीलमणिभिर्विहिते भवत्याः पङ्क्तिदृढे परमपुरुषपादरक्षे मन्ये समाश्रितजनस्य तवानुभावात् उन्मोचिते सुकृतदुष्कृतशृङ्गले द्वे उद्गीर्णगाढतमसो हरिनीलभङ्गाः ताराविशेषरुचिराणि च मौक्तिकानि त्वत्सङ्गमात् सरसिजेक्षणपादरक्षे संयोजयन्ति निशया भवमौलिचन्द्रं विष्णोपदेन कठिनघटिता मणिपादुके त्वं वक्तेन्द्रनीलरुचिः व्यक्तेन्द्रनीलरुचिः उज्ज्वलमौक्तिकश्रीः कालेषु दिव्यसि मरुद्भिः उदीर्यमाना कादम्बिनीव परिदः स्फुरवारिबिन्दुः भासा स्वया भगवतो मणिपादरक्षे मुक्तान्विता मरगतोपलबद्धतिस्ते नित्यावगाहनसहं सकलस्य जन्तोः गङ्गान्वितं जनयस्तीव समुद्रमन्यं सूर्यात्मजा हरिशिला मणिपङ्क्तिलक्ष्यात् त्वां नित्यमाश्रितवती मणिपादरक्षे आदौ जनार्दनपदे क्षणमाद्रलग्नाम् आसन्नमौक्तिकरुचा असदीव गङ्गां पर्यन्तसङ्घटितबासुरपद्मरागाः पद्मोदरप्रमरकान्तिमुषस्त्वदीयाः त्वत्संश्रयेन चरणावनिचक्रनीलाः पीताम्बरेण पुरुषेण तुलां लभन्ते शङ्गे पदावनि सदा परिचिन्वदी त्वं रङ्गेशितुश्चरणपङ्कजसौकुमार्यम् अग्रे महोभिः अरुणोपलमौक्तिकानां प्राज्यामि निक्षिपसि पल्लवपुष्पपङ्क्तिं निर्गच्छता चरणरक्षिणि नीयमाना रङ्गेश्वरेण भवती रणदीक्षितेन सूते सुरारिसुपटी नयनाम्बुजानां ज्योत्स्नीं निशामिव सितासितरत्नभासा मरगदहरिताङ्गी मेतुरा पद्मरागैः अभिनवजलबिन्दुव्यक्तमुक्ताफलश्रीः कलयसि पदरक्षे कृष्णमेघप्रचारात् कनकसरितनूपे साद्वलं क्षेत्रकोपं विरचितसुरसिन्धोः विष्णुपादारविन्दात् समधिकमनुभावं पादुके दर्शयन्ती बलबिदुबलमुक्ता पद्मरागप्रकाशैः परिणमयसि नूनं प्राप्तशोणं प्रयागं विविधमणिमयूकैः व्यक्तपक्षां विचित्रैः जलनिधिदुहितुस्त्वां वेद्मिलीलाचकोरीम् अनिशमविकलानां पादुके रङ्गभर्तुः चरणनकमणीनां चन्द्रिकाम् अभिपन्दीं चरणकमलसेवा सङ्गिनां रङ्गभर्तुः विनयकरिमभाजां वर्जितैराधपत्रैः पुनरभिपदरक्षे पुष्यसि त्वं सुराणां बहुविधमणिकान्त्या बर्हि पिञ्चादपत्रं
मरकतरुचिपत्रा मौक्तिकस्मेरपुष्पा स्फुटकिशलयशोभा पासुरै पद्मरागैः फलमखिलमुदारा रङ्गनाथस्य पादे कलयसि भवती नः कल्पवल्लीव काचित् बहुमणिरुचिराङ्गीं रङ्गनाथस्य पादात् निजशिरसि गिरीशो निक्षिपन् पादुके त्वां स्मरति ललितमन्तर्लालनीयं भवान्याः तरलकनकलापं षण्मुखस्योपवाह्यं विविधमणिसमुद्रैः व्यक्तमापादयन्तीं दिवसरजनीसन्ध्या यौगपत्यं मयूकैः उपनिषदुपगीतां पादुके रङ्गिणस्त्वाम् अघटितघटनार्हां शक्तिमालोचयामः सकलमिदमवन्द्ये शासने स्थापयन्ती मुरमदनपथस्था मौक्तिकादिप्रकारा प्रकटयसि विशुद्धश्यामशक्तादिरूपान् फलपरिणतिभेदान् प्राणिनां पादुके त्वं प्रदिशति मुदमश्नोः पादुके देहभाजां शतमकमणिपङ्क्तिः सार्गिणस्तुल्यवर्णा परिसरनिहितैस्ते पद्मरागप्रदीपैः घनतरपरिणद्धा गज्जलश्यामिकेव कलयाभिहानिरहितेषु सदा तव मौक्तिकेषु परितः प्रतते उपरज्यमानहरिणाङ्गतुला हरिपादुके हरिशिलामहसा मरकतपत्रला रुचिरविद्रुमपल्लविता पृथुतरमौक्तिकस्तबकिता निगमैस्सुरभिः उपवनदेवतेव चरणावनिरङ्गपदे अभिलषतो विहारम् अभिगम्य पदं स्पृशसि सदोत्तुङ्गे रङ्गक्षितिरमणपादप्रणयिनी त्वथालोके तत्तन्मणिकिरणसम्भेदकलुषे प्रतिस्रोतो वृत्त्या प्रतितरुचिभेदं न सहते नवाम्बस्वाच्छन्द्यं नमतमरकोटीरमकरः जनयसि पदावनि त्वं मुक्ताशोणमणिचक्रनीलरुचा नखरुचिसन्दधिरुचिरां नन्दकनिस्त्रिंशसम्पदं सौरेः जनयसि पदावनि त्वं मुक्ताशोणमणिचक्रनीलरुचा नखरुचिसन्दधिरुचिरां नन्दकनिस्त्रिंशसम्पदं सौरेः कवितार्घ्यसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे बहुरत्नपद्धतिषोडशी कवितार्घ्यसिंहाय कल्याणगुणशालिने श्रीमदे वेङ्कटेशाय वेदान्तगुरवे नमः।